वसते लक्ष्मी करमध्ये सरस्वती करमूले स्थिता गौरी प्रभाते करदर्शनं पाणभेदः करमूले तु गोविन्दः प्रभाते करदर्शनं प्रभातभूमिश्लोकः समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्ने नमस्तुभ्यं पादस्य सङ्गमस्वमे सूर्योदयश्लोकः ब्रह्मस्वरूपमुदये मध्याह्ने तु महेश्वरं साहध्यायेत् सदा विष्णो त्रिमूर्तिं च दिवाकरं स्नानश्लोकः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी जलेऽस्मिन् सन्निधिं कुरु नमस्कारश्लोकः त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्व मम देवदेव भस्मधारणश्लोकः श्रीहरं च पवित्रं च शोकनिवारणं लोके वशीकरं पुंसां भस्म त्रैलोक्यपावनं भोजनपूर्वश्लोकाः ब्रह्मार्पणं ब्रह्महवि ब्रह्माणो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः वसां जन्नं सदुर्विधम् अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे ज्ञानैश्वैराग्यसिद्ध्यर्थ भिक्षां देहि च पार्वती त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पये गृहान समूहो भूत्वा प्रसीद परमेश्वर भोजनानन्तरश्लोक अगस्त्यं वैनतेयं च समीच बडवाबालनम् आधारपरिणामार्थं वरामि च वृकोदरं सन्ध्यादीपदशनं श्लोका दीपज्योति परं ब्रह्म दीपज्योति जनार्दनः दीपो हरतु मे पाप दीपं ज्योतिर्नमोऽस्तु ते शुभङ्करोति कल्याणम् आरोग्यन्दनसम्पदः शत्रुबुद्धिविनाशाय द्विपज्योतिर्नमोऽस्तु ते निद्राश्लोकाः रामं स्कन्दं हनुमन्तं वैनदेयं मृगोदरं शयनेय स्मरणे निध्य दुःस्वप्नस्तस्य नश्यति अपराधक्षमापणस्तोत्रम् अपराधसहस्राणि क्रियन्ते हरे संभया दासोऽयमिता मां बद्ध्वा समस्व परमेश्वर करचरणाकृतं वां कर्म वा कायजं वां श्रवणं नयनजं वां मानसं पापराधं वा भराधं विहितमविहितं वां सर्वमेतत्क्षमस्व शिव शिव करणाब्दे श्री महादेव शम्भो कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्य सकलं परस्मै नारायणायति समर्पयामि देवतास्तोत्रं कार्यप्रारम्भस्तोत्रं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरद्वघ्नाख्या पारिषद्ध्या परस्तदं वघ्नं लग्नं सततं वष्पाक्षयनं तमाश्रये गणेशस्तोत्रं वक्रतुण्डं महाकाय सूर्यकोटिसमप्रभः निर्विघ्नं गुरुमे देव सर्वकर्तेषु सर्वथा अगजाननपद्मार्कं गजाननम् अहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तं भास्महे विष्णुस्तोत्रं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं वष्पादालं गगनसदृशं महवर्णं शुभङ्गं लक्ष्मीकान्तं कमलनयनं योगिगृध्यानगम्यं वाङ्गविष्णुं भवभयहरं सर्वलोकैकनाथं गायत्रीमन्त्रं ॐ शिवस्तोत्रं त्र्यम्बकं यजामहे सुगन्धिं पुण्यवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताः वन्दे शम्भुमुखापतिं सुरगुरुं